नमस्कारः। दशमश्रेण्याः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं सप्तमपाठस्य ग-भागं पठामः। पाठस्यारम्भे कश्चन वार्तालापः प्रदत्तः वर्तते। अधुना वयं ध्यानेन वार्तालापं पठामः। अहो कीदृशं रमणीयम् उद्यानम्। बाढम् अतिशोभनम्। अत्र तु आम्रवृक्षाः अपि सन्ति। अहं तान् गणितवान्। अस्मिन् उपवने 20 आम्रवृक्षाः सन्ति। किं त्वया गणिताः? मया आम्रवृक्षाः नैव गणिताः, परन्तु निम्बवृक्षाणां गणना कृता। तेषां संख्या 25 अस्ति। त्वम् उद्यानं परितः परिभ्रम्य मह्यं निवेदय। अत्र कति अशोकवृक्षाः सन्ति? श्रीमन्, अत्र 50 अशोकवृक्षाः सन्ति। अहो, एषः सुगन्धः कुतः आयाति? सुगन्धस्तु मया अपि अनुभूयते। पश्य, उद्यानस्य पूर्वभागे एका पुष्पवाटिका विद्यते। ततः एव समायाति सुगन्धः। तत्र चलित्वा पश्यावः। अत्र तु शताधिकाः पाटलपादपाः सन्ति। अहं पाटलपुष्पाणि गणयामि। अस्यां वाटिकायां 40 विकसितानि, 35 च अर्धविकसितानि कुसुमानि सन्ति। मित्र, यावत् त्वया पाटलपुष्पाणि गणितानि, तावत् मया गन्धकुसुमानि गणितानि। अत्र 54 गन्धकुसुमानि वर्तन्ते। येषां सुगन्धः सर्वत्र प्रसरति। वातावरणं सुरभितं सुरम्यं च करोति। मित्राणि, एकतः आरभ्य 100 यावत् संख्याः जानीमः एव वयम्। अतः उपरि प्रदत्तवार्तालापात् संख्यावाचकानि पदानि चित्वा अधः प्रदत्ततालिकायां लिखन्तु। वार्तालापस्य तृतीये वाक्ये 20 इति संख्यावाचिपदम् अस्ति। एतत् पदं तालिकायां स्थापयामः। ततः अग्रिमे वाक्ये 25 इति संख्यावाचिपदम् अस्ति। एतदपि तालिकायां स्थापयामः। अनुच्छेदे यशोवर्धनस्य वाक्ये अग्रिमा संख्यावाचिपदम् अस्ति 50 इति। अन्तिमे वाक्ये वयं पश्यामः यत् 40, 35 च इति संख्यावाचिपदद्वयम् अस्ति। तालिकायां स्थापयामः। अन्तिमे वाक्ये तु एकमेव संख्यावाचिपदम् अस्ति 54 इति। तालिकायां स्थापयामः। किं भवन्तः जानन्ति वा यत् तालिकायां ये संख्यावाचिनः शब्दाः सन्ति ते कस्मिन् लिङ्गे सन्ति, किञ्च एतेषु वचनभेदः अस्ति इति? यदि जानन्ति, तथापि कांश्चन नूतनान् नियमान् अत्र अवगच्छामः। नियमाः एवं सन्ति। 29 इति संख्यातः आरभ्य 99 इति संख्यां यावत् संख्याः नित्यस्त्रीलिङ्गे भवन्ति। एताः संख्याः एकवचने भवन्ति। येषां संख्यावाचिनां शब्दानाम् अन्ते तिः इति श्रूयते, तेषां रूपाणि मतिशब्दवत् भवन्ति। यथा 20। अत्र वयं तिः इति पदस्य अन्ते शृणुमः। अतः मतिशब्दवत् रूपाणि एकवारं वदामः। जानन्ति किल भवन्तः मतिशब्दस्य रूपाणि? यदि जानन्ति, तर्हि मात्रम् एकवचनस्य रूपाणि वदन्तु।
मतिः, मतिं, मत्या, मत्यै, मत्याः, मत्याः, मत्यां, हे मते। अधुना एतानि रूपाणि दृष्ट्वा एवमेव 20 इति शब्दस्य रूपाणि अपि वदामः। 20, 20, 20, 20, 20, 20, 20, हे 20। एवमेव 21तः आरभ्य 29पर्यन्तं तथा च 70तः आरभ्य 99पर्यन्तं रूपाणि भवन्ति। 60 इति संख्यावाचिपदस्य रूपाणि अपि मतिशब्दवत् एव भवन्ति। 30 इति संख्यातः आरभ्य 59 इति संख्यां यावत् संख्यानां रूपाणि मतिशब्दवत् न भवन्ति, अपितु सरित् इति शब्दवत् भवन्ति। पश्यन्तु, सरित् इत्यत्र अन्ते त इति वर्णः अस्ति। 30 इत्यत्रापि अन्ते त इत्येव अस्ति। अतः सरित् इति शब्दस्य एकवचनस्य सर्वाणि रूपाणि किञ्चित् स्मरामः। सरित्, सरितं, सरिता, सरिते, सरितः, सरितः, सरिति, हे सरित्। अधुना एतानि रूपाणि दृष्ट्वा 30 इति शब्दस्य रूपाणि अपि वदन्तु। 30, 30, 30, 30, 30, 30, 30, हे 30। इतः अग्रे 59 इति संख्यां यावत् सर्वाणि रूपाणि एवमेव एकवचने भविष्यन्ति। अस्तु, वयम् 1तः आरभ्य 99 इति संख्यां यावत् संख्यानां किं लिङ्गं भवति इति ज्ञातवन्तः। अधुना अधोलिखितरिक्तस्थानानां पूर्तिं कुर्मः। सर्वत्र रिक्तस्थानात् पूर्वं संख्या अङ्केषु प्रदत्ता अस्ति। भवन्तः शब्देषु परिवर्तनं कुर्वन्तु, रिक्तस्थाने च पूरयन्तु। प्रथमं वाक्यम् एवं भवति: अस्मिन् उपवने आम्रवृक्षाः सन्ति। अत्र कोष्ठके का संख्या लिखिता अस्ति? आम्, समीचीनम्। कोष्ठके 20 इति संख्या लिखिता अस्ति। 20 इति संख्या कस्मिन् लिङ्गे भवति? नित्यस्त्रीलिङ्गे भवति। एषा संख्या कस्मिन् वचने भवति? साधु, 20 इति संख्या एकवचने भवति। एवं तर्हि रिक्तस्थाने पूरयामः। अस्मिन् उपवने 20 आम्रवृक्षाः सन्ति इति वाक्यं भवति। अधुना अग्रिमं वाक्यं पश्यामः। उद्याने अशोकवृक्षाः सन्ति। अत्र कोष्ठके 50 इति संख्या लिखिता अस्ति। 50 इति संख्याशब्दः स्त्रीलिङ्गे एकवचने च भवति। 50 इति संख्याशब्दं रिक्तस्थाने पूरयामः। उद्याने 50 अशोकवृक्षाः सन्ति इति वाक्यं भवति। अग्रिमं वाक्यं पश्यन्तु। वाटिकायां विकसितानि च अर्धविकसितानि कुसुमानि सन्ति। अत्र प्रथमे कोष्ठके का संख्या अस्ति? 40 इति संख्या अस्ति। 40 इति पदं स्त्रीलिङ्गे एकवचने च भवति इति वयं पूर्वं पठितवन्तः। अतः 40 इति संख्यापदं रिक्तस्थाने पूरयामः। द्वितीये कोष्ठके का संख्या अस्ति? द्वितीये कोष्ठके 35 इति संख्या अस्ति। 35 इति पदं स्त्रीलिङ्गे एकवचने च भवति। 35 इति संख्यापदं
रिक्तस्थाने पूरयामः। अधुना अग्रिमं रिक्तस्थानं पूरयामः। वाटिकायां गन्धकुसुमानि सन्ति। अत्र कोष्ठके 54 इति संख्या लिखिता अस्ति। 54 इति संख्या एकवचने नित्यस्त्रीलिङ्गे च भवति। अतः 54 इति संख्यापदं रिक्तस्थाने पूरयामः। अधुना अन्तिमं वाक्यं पश्यन्तु। उद्याने निम्बवृक्षाः सन्ति। अत्र कोष्ठके 25 इति संख्या अस्ति। 25 इति पदमपि स्त्रीलिङ्गे एकवचने च भवति। अतः 25 इति संख्यापदं रिक्तस्थाने पूरयामः। अधुना अधोलिखितानां प्रश्नानाम् उत्तराणि लिखन्तु। एतत् वाक्यं ध्यानेन पठन्तु। श्रावयामि एकां कथां यत्र वानराणां वरिष्ठस्य यूथपतेः उपदेशम् अवमत्य वानराः दुःखिनः भवन्ति। किम् अस्मिन् वाक्ये किमपि संख्यापदम् अस्ति वा? एकम् इति संख्यापदम् अस्ति। तर्हि अधुना अधोलिखितेषु यत् समीचीनम् अस्ति तत्र शुद्धम् इति चिह्नं स्थापयन्तु। अस्मिन् वाक्ये एकम् इति संख्यावाचिपदम् नपुंसकलिङ्गे बहुवचने अस्ति, पुल्लिङ्गे द्विवचने अस्ति, नित्यस्त्रीलिङ्गे अस्ति, स्त्रीलिङ्गे एकवचने द्वितीयायां विभक्तौ अस्ति। किम् अत्र एकाम् इति पदं नपुंसकलिङ्गे बहुवचने अस्ति वा? न। तर्हि किम् पुल्लिङ्गे द्विवचने अस्ति वा? न। किं तर्हि नित्यस्त्रीलिङ्गे अस्ति वा? नैव। एतत् पदं तु स्त्रीलिङ्गे एकवचने द्वितीयायां विभक्तौ अस्ति। अतः अत्रैव शुद्धम् इति चिह्नं स्थापयामः। आज्ञा गुरूणां हि अविचारणीया इति द्वितीयस्य पाठस्य इतोपि एकं वाक्यं पश्यन्तु। तेषां मेषाणां मध्ये एको मेषः जिह्वालोलुपतया अहर्निशं महानसं प्रविश्य तद्भक्ष्यति। अस्मिन् वाक्ये एकः इति संख्यावाचिपदम् नपुंसकलिङ्गे अस्ति, स्त्रीलिङ्गे द्विवचने च अस्ति, पुल्लिङ्गे बहुवचने च अस्ति, पुल्लिङ्गे एकवचने च अस्ति। अत्र प्रथमम् उत्तरत्रयं सम्यक् नास्ति। वाक्ये एकः इति संख्यावाचिपदं पुल्लिङ्गे एकवचने च अस्ति इति चतुर्थम् उत्तरं सम्यक् अस्ति। अत्र मेषः इति विशेष्यपदं पुल्लिङ्गे अस्ति। अतः एकः इति विशेषणपदमपि पुल्लिङ्गे एव भवति। अधुना अग्रिमं वाक्यं ध्यानेन शृण्वन्तु। पश्य एतत् भारतस्य मानचित्रे अंकितम् एकस्य महापुरुषस्य चित्रम्। किं किम् उपादेयम् इति तृतीये अध्याये इदं वाक्यम् अस्ति। अत्र एकस्य इति संख्यावाचिपदम् अस्ति। तर्हि वदन्तु अधोलिखितेषु किं वाक्यं समीचीनम् अस्ति? एकस्य इति विशेष्यपदम् अस्ति। एकस्य इति संख्यावाचिपदं नपुंसकलिङ्गे अस्ति। एकस्य इति संख्यावाचिपदं नित्यबहुवचने अस्ति। एकस्य इति संख्यावाचिपदं नित्य एकवचने पुल्लिङ्गे च अस्ति। अत्र प्रथमं वाक्यं सम्यक् नास्ति, यतः संख्या विशेष्यं न भवति, संख्या तु विशेषणं भवति। द्वितीयं वाक्यम् अपि सम्यक् नास्ति, यतः अस्मिन् वाक्ये एकस्य इति संख्यापदं नपुंसकलिङ्गे नास्ति। तृतीयं वाक्यम् अपि अशुद्धम् अस्ति, यतः एक इति संख्यावाचिपदं बहुवचने न भवति। एकस्य इति संख्यावाचिपदं नित्य एकवचने
पुल्लिङ्गे च अस्ति इति चतुर्थं वाक्यमेव सम्यक् अस्ति। अग्रिमं वाक्यं पश्यन्तु। भारतस्य चतस्रुषु दिक्षु मठचतुष्टयं स्थापयित्वा महत्त्वपूर्णं कार्यं कृतवान्। एतत् वाक्यं वयं किं किम् उपादेयम् इति पाठस्य योग्यताविस्तारे पठितुं शक्नुमः। इदानीम् आम् अथवा न इति अधोलिखितानाम् उत्तरं यच्छन्तु। चतस्रुषु इति रूपं स्त्रीलिङ्गे अस्ति? आम्। वाक्ये दिक्षु इति विशेषणपदम् अस्ति? न। चतस्रुषु इति पदं नित्यबहुवचने भवति? आम्। चतस्रुषु इति विशेषणपदम् अस्ति? आम्। दिक्षु इति पदं नपुंसकलिङ्गे अस्ति? न। अधुना नास्ति त्यागसमं सुखम् इति पाठस्य वाक्यं पश्यन्तु। विप्र उवाच यदि भवान् प्रीतः तदा त्वत्तः एकस्य चक्षुषः दानम् इच्छामि इति। अस्मिन् वाक्ये एकस्य इति संख्यावाचिपदं पुल्लिङ्गे अस्ति। चक्षुषः इति पदम् एकस्य इति पदस्य विशेषणम् अस्ति। एकस्य इति पदं नपुंसकलिङ्गे अस्ति। एकस्य इति पदं नित्यद्विवचने अस्ति। अत्र प्रथमं वाक्यद्वयं सम्यक् नास्ति। अन्तिमं वाक्यम् अपि सम्यक् नास्ति। एकस्य इति पदं नपुंसकलिङ्गे अस्ति इति तृतीयं वाक्यं सम्यक् अस्ति, यतः एकस्य इति संख्यापदस्य विशेष्यं चक्षुषः इति पदं नपुंसकलिङ्गे अस्ति। अधुना अधोलिखितेषु वाक्येषु संख्यापदानां लिङ्गं, विभक्तिं, वचनं च वदन्तु। इत्युक्त्वा स राजा वैद्योक्तविधिना नीलोत्पलम् इव एकं चक्षुः शनैः अक्षतम् उत्पाट्य प्रीत्या याचकाय समर्पितवान्। नास्ति त्यागसमं सुखम् इति पाठस्य वाक्यम् इदम्। अत्र एकम् इति संख्यावाचिपदं नपुंसकलिङ्गे एकवचने द्वितीया विभक्तौ च अस्ति। दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य। एषा श्लोकस्य पङ्क्तिः नास्ति त्यागसमं सुखम् इति पाठस्य योग्यताविस्तारे अस्ति। अत्र तिस्रः इति संख्यावाचिपदं स्त्रीलिङ्गे नित्यबहुवचने प्रथमायां विभक्तौ च भवति। अधुना अग्रिमं वाक्यं वदन्तु। 24 पक्षाः एव पर्वाणि। एतत् वाक्यं कालोहम् इति 11 पाठे अस्ति। अस्मिन् वाक्ये 24 इति संख्यापदम् अस्ति। एतत् पदं नित्यस्त्रीलिङ्गे एकवचने प्रथमायाञ्च विभक्तौ अस्ति। अधुना अग्रिमं वाक्यं पश्यन्तु। तस्य उपदेशस्य एव एकम् अंशम् अद्य वयं पठामः किल। इदं वाक्यम् अभ्यासवशगं मनः इत्यस्मिन् पाठे अस्ति। अत्र एकम् इति संख्यावाचिपदम् एकवचने पुल्लिङ्गे द्वितीयायाञ्च विभक्तौ अस्ति। एतस्य एव पाठस्य योग्यताविस्तारस्य एकं वाक्यम् इतोपि पश्यन्तु। अस्मिन् ग्रन्थे 18 अध्यायाः 700 च श्लोकाः सन्ति इति। अत्र प्रथमा संख्या अस्ति 18 इति। इयं संख्या पुल्लिङ्गे बहुवचने प्रथमायां विभक्तौ च अस्ति। श्लोके अपरा संख्या अस्ति 700 इति। 700 अर्थात् 700। 700 इति संख्या कस्मिन् लिङ्गे भवति? 700 इति पदं नपुंसकलिङ्गे एकवचने भवति। अग्रिमं वाक्यं पश्यन्तु। एकस्याः लघुनाटिकायाः प्रस्तुतिं करिष्यामः।
इदं वाक्यं रमणीया हि सृष्टिः एषा इति पाठस्य प्रस्तावनायाम् अस्ति। अत्र एकस्याः इति संख्यावाचिपदं स्त्रीलिङ्गे नित्य एकवचने च अस्ति। अधुना अग्रिमं वाक्यं दृष्ट्वा वदन्तु यत् एतत् वाक्यं कस्मिन् पाठे अस्ति? सूर्यस्य द्वे गती उत्तरायणं दक्षिणायनं च इति। इदं वाक्यं तु कालोहम् इति पाठे अस्ति। तर्हि अत्र संख्यावाचिपदस्य विषये किञ्चित् वदन्तु। अत्र द्वे इति संख्यावाचिपदं स्त्रीलिङ्गे नित्यद्विवचने च अस्ति। एतस्य एव पाठस्य इतोपि कानिचन वाक्यानि पश्यन्तु। मन्ये 12 चक्राणि एव 12 मासाः, 8 अराणि एव 8 प्रहराः। अत्र वाक्ये प्रथमं 12 इति संख्यापदं नपुंसकलिङ्गे नित्यबहुवचने च अस्ति। द्वितीयं 12 इति संख्यापदं पुल्लिङ्गे नित्यबहुवचने च अस्ति। तृतीयं 8 इति संख्यापदं नपुंसकलिङ्गे बहुवचने च अस्ति। चतुर्थं 8 इति संख्यापदं पुल्लिङ्गे नित्यबहुवचने च अस्ति। ततः अग्रे वाक्यम् अस्ति कृतयुगं त्रेतायुगं द्वापरयुगं कलियुगं चेति 4 युगानि। अत्र 4 इति संख्यावाचिपदं नपुंसकलिङ्गे बहुवचने च अस्ति। 4 युगानां समूहः एव महायुगम्। अत्र 4 इति संख्यापदं नपुंसकलिङ्गे बहुवचने च अस्ति। अधुना वाक्यम् अस्ति 71 महायुगानाम् एकं मन्वन्तरम्। अस्मिन् वाक्ये 71 महायुगानाम् इति संख्यायुक्तं समासपदम् अस्ति। अत्र कथं जानीमः यत् संख्याशब्दस्य किं लिङ्गं किं वचनम् अस्ति? तन्निमित्तम् एतस्य समस्तपदस्य विग्रहः करणीयः। 71 महायुगानाम् इति एतस्य विग्रहः भवति। अधुना वयं संख्यापदं दृष्ट्वा वक्तुं शक्नुमः यत् 71 इति संख्यापदं नित्यस्त्रीलिङ्गे एकवचने च अस्ति। एवमेव अग्रिमं वाक्यं पश्यन्तु 14 मन्वन्तराणां समूहः कल्पः इति। अत्रापि पूर्ववत् संख्यायुक्तस्य पदस्य विग्रहं कुर्मः। 14 मन्वन्तराणाम् इति विग्रहः भवति। मन्वन्तर इति शब्दः नपुंसकलिङ्गे भवति। अतः वक्तुं शक्नुमः यत् 14 इति संख्यावाचिपदमपि नपुंसकलिङ्गे नित्यबहुवचने च अस्ति। अग्रे वाक्यम् अस्ति एकः कल्पः एव ब्रह्मणः एकं दिनम् इति। अत्र प्रथमः एकः इति शब्दः पुल्लिङ्गे, द्वितीयः एकं शब्दः च नपुंसकलिङ्गे अस्ति। ब्रह्मणः आयुः 100 वर्षाणि। अत्र 100 इति संख्यावाचिपदम् एकवचने नपुंसकलिङ्गे च अस्ति। एवं प्रकारेण संख्यानां लिङ्गं वचनं च ज्ञातव्यम्। एवम् अनेन सह संख्या इति पाठस्य तृतीयः भागः अत्रैव समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।